श्री महागणपतये नमः। ॐ श्री महागणपतये नमः। ॐ अस्य श्री महागणपति सहस्रनामस्तोत्रमन्त्रस्य महागणपतिः ऋषिः अनुष्टुप् छन्दः महागणपतिर्देवता। गं बीजं हुं शक्तिः स्वाहा कीलकं चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजानन भीमः प्रमोद आमोद शूरनन्दो मदत्कटः हेरम्बः संवरः शम्भुर्लम्बकर्णो महाबलः नन्दनो लम्पटो भीरुर्मेघनादो गणञ्जय विनायको विरूपाक्षो धीरशूरो परप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादन रुद्रप्रियो गणाध्यक्षो उमापुत्रो घनाशन कुमारगुरुरीशान पुत्रो मूषकवाहन सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः सालकः संमितो मितः कुष्माण्डसामसम्भूतिर्दुर्जयो धुर्जयो जयः भूपतिर्भुवनपतिर्भूतनां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्घृणि कविः कवीनां वृषभो ब्रह्मणां ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मय पुरन्तस्थ सूर्यमण्डलमध्यगः कराहति ध्वस्तसिन्धुसलिलः पुषदन्तभिः उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यः तदैत्यश्रीपादहति जितक्षितिः सद्यो जातः शरणमुञ्ज मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रसहनो गुणिनाद प्रतिष्ठितः स्वरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीतम्बरः खण्डरागः खण्डेन्दुकृतशेखरः चित्राङ्कश्यामदशनो भालचन्द्रश्चतुर्भुजः योगाधिपस्तारकस्थ पुरुषो गजकर्णकः गणाधिराजो विजय स्थिरो गजपतिध्वजी देवदेवः स्मर प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादनादभिन्नबलाहकः वराहाराधनो मृत्युञ्जयो व्याघ्रजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभुः शम्भुतेजः शिवशोकहारि गौरी सुखावः उमङ्गमालजो गौरी तेजोभुः स्वर्धुनी भवः यज्ञकायो महानादो गिरिभस्माशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः ब्रह्माण्ड कुम्भशिद्व्योमो भालः सत्यशिरोरुह जगज्जन्मलयोन्मेष निमेषज्ञर्कसो मदृक् गिरीन्द्रैकारदो धर्मा धर्मश्च सामबृंहितः ग्रहर्क सदशनो वाणी जिह्ववासवनाशिकः कुलाचलं सहसोमार्क घण्टो रुद्रो शिरोधरः। नदीनादाभुजः सर्पाङ्गुलीकतारकानखः भ्रूमध्य संस्थितकारो ब्रह्मविद्यामदोत्कटिः व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्णवोदरः कुक्षिस्थ यक्ष गन्धर्व रक्ष किन्नर मानुषः पृथ्वीकाटिः सृष्टिलिङ्गः शैलरुर्दस्रजानुकः पातालजङ्घमोनिपात्कालङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालान्निश्चलाः हृत्पद्माकर्णिकाशाली वियत्केली सरोवरः सद्भक्तध्याननिगडः पूजवारी निवारितः प्रतापी कश्यपसुतो गणपो विष्टपिवलि यशस्वी धार्मिकः स्योजः प्रथमः प्रथमेश्वरः चिन्तामणि द्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्रशिरो धृतपादो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदाभूषितासनः सकामदायिनी पीठः सुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्यनित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः उन्नतप्रापदो गूढगुल्फसंवृत्तपार्षणिक पीनजङ्घः शिष्टजानुः स्थूलरुः प्रोन्मत्कटिः निम्ननाभिः स्थूलकुक्षी पीनभक्ष्या बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बुश्चलम्बनाशिकः भग्नवामरदस्तुङ्ग सभ्यदन्तो महाहनुः द्रश्वनेत्रत्रयः शूर्पकर्णो निबीडमस्तकः स्तवकाकारकुम्भाग्रो रत्नमौली निरङ्कुशः सर्पहारकटिसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटिरकटाकः सर्पग्रैवेयकाङ्गदः सर्पकक्ष्योदराबन्धः सर्पराजो भरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तक्षणो रक्तकारो रक्तताल्योष्ठपल्लवः श्वेतः श्वेताम्बरधरः श्वेतमाल्यविभूषणः श्वेतपत्ररुचिरः श्वेतचामरवीजितः सर्वावयवसम्पूर्ण सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्य सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदैकाकरः सार्ङ्गी बीजपूरी गदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलः शाली मञ्जरी भृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैकाकरो वशी अक्षमालाधरो ज्ञानमुद्रवान्मुद्गरायुधः पुरण्पात्रीकम्बुधारो विधृताली समुद्गकः मातुलिङ्गाधरश्च्युतकलिकाभृत्कुठारवान् पुष्करस्थस्वरणघटी पुरणरत्नाभिवर्षकः भारती सुन्दरीनाथो विनयकारति प्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमा रामेश पूर्वाङ्गो दक्षिणो मा महेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः आमोदमोदजननः सप्रमोद प्रमोज्जनः समेधित समृद्धि श्रीरुद्धि प्रवर्तकः दत्त सौमुख्य सुमुखः कान्तिकन्दलिताश्रयः मदनावत्यश्रिताङ्घ्रीकृत्तदौर्मुख्य दुर्मुखः विघ्नसम्पल्लवोपघ्न सेवन्निद्रमदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्ति सत्कृतः तीव्र प्रसन्न नयनो ज्वालिनी पालितैकदृक् मोहिनी मोहन भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्र श्रीरधिष्ठिता वसुन्धरः वसुन्धरा मदोन्नद्ध महा। महाशङ्खनिधि प्रभुः। नमद्वसुमति मौळि महापद्मनिधि प्रभुः। सर्वसद्गुरु संसेव्यः शोचिष्केशहुदाश्रयः। ईशानमूर्ध देवेन्द्र शिखा पवननन्दनः। अग्रप्रत्यग्रनयनो दिव्यस्त्राणं प्रयोगवित्। ऐरावतादि सर्वाशा वारणाभरणप्रियः। वज्राद्यस्त्र परिवारो गणचण्ड समाश्रयः। जया जय परिवारो विजया विजयावः। अजितार्चित पादाब्जो नित्य नित्यावतंसितः। विलासिनी कृतोल्लासः सौन्धि सौन्दर्यमण्डितः। अनन्तानन्त सुखदः सुमङ्गल सुमङ्गलः। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः। सुभगा संश्रित पदो ललिता ललिताश्रयः। कामिनी कामनः काम मालिनी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्त पदो वाचा सिद्धो वागीश्वरी पतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्रीमुद्रित पादाब्जो हुं बीजतुङ्ग शक्तिकः। विश्वादिजनन त्राणः स्वाहा शक्तिः सकीलकः। अमृताभिकृतावास मदघूर्णितलोचनः। उच्छिष्ट गण उच्छिष्ट गणेशो गणनायकः। सर्वकालिक संसिद्धिर्नित्यशैवो दिगम्बरः। अनपायोऽनन्तदृष्टिर्प्रमेयो अजरामरः। अनाविलो प्रतिरथो ह्यच्युतो मृतमक्षरम्। अप्रतर्क्योऽक्षयो जयो नाधारो नामयो मलः। अमोघ सिद्धिरद्वैतमघोरो प्रमिताननः। अनाकारब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आखुकेतन आशापूरक आखु महारथः। इक्षुसागर मध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीरिक्षुचापानिसेवितः। इन्द्रगोप समान श्रीरिन्द्रनील समद्युतिः। इन्दिवरदलश्याम इन्दुमण्डल निर्मलः। इदं प्रिय इडभाग इराधामेन्दिरा प्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानश्रुत इतिह। ईषणात्रयकल्पान्त इहमत्र विवर्जितः। उपेन्द्र ऊडुभृन्मौलिरुण्डेरकबलिप्रियः। उन्नतानन्द उत्तुङ्ग उदर त्रिदशाग्रणिः। ऊर्जसानुस्मलमद ऊहापोह दुरासदः। ऋग्यजुसाम सम्भूतिर्वृद्धिसिद्धिप्रदायकः। ऋजुचितैकसुलभ ऋणत्रय विमोचकः। लुप्तविघ्न स्वभक्तानां लुप्तशक्तिः सुरद्विषां। लुप्तशिर्विमुखार्चानां लुतविस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिल दैत्यश्रीरेधिताखिल संशयः। ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः। ऐरमद समन्वेष ऐरावत निभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधिपतिः। औदार्यनिधिरौद्धत्य धुर्य औन्नत्य निःश्वनः। अङ्कुशः सुरनागानामङ्कुशः सुरविद्विषः। असमस्तविसर्गान्त परेषु परिकीर्तितः। कमण्डलुधरः कल्पः कपर्दिकलभाननः। कर्मसाक्षी कर्मकर्ता कर्म कर्म फलप्रदः। कदम्ब गोलकाकारः कुष्मण्ड गणनायकः। कारुण्यदेह कपिलः कथकः कटिसूत्रभृत्। खर्व खड्ग प्रिय खड्ग खन्तन्तस्थ खनिर्मलः। खल्वट शृङ्गनिलयः खट्वाङ्गी खदुरासः। गुणाढ्यो गहनो गस्थो गद्य पद्य सुधार्णवः। गद्यगानो प्रियो गर्जो गीत गीर्वाण पूर्वजः। गुह्याचार। विद्यागमनिरूपितः। गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोर्गुरुः। घण्टा घर्घरि कामाली घटो कुम्भो घटोदरः। चण्डश्चण्डेश्वर सुहृच्चण्डीश्चण्ड विक्रमः। चराचरपतिश्चिन्तामणि चर्वणलालशः। छन्दश्छन्दो वपुश्छन्दो दुर्लक्षश्छन्द विग्रह। जगद्योनि जगत्साक्षी जगदीशो जगन्मयः। जपो जप परो जप्यो जिह्वा सिंहासन प्रभुः। झलज्झलोल्लसद्दान झङ्कारी भ्रमराकुलः। झङ्कार स्पार सङ्ग्रावश्झङ्कारी मणिनूपुरः। ठद्वयी पल्लवान्तःस्था सर्वमन्त्रैकसिद्धिदः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिम प्रियः। ढक्कनीदानमुदितो ढौकढुण्डी विनायकः। तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणु प्रियः स्थाता स्थावरं जङ्गमं जगत्। दक्षयज्ञ प्रमोथानो दाता दानवमोहनः। दयावान् दिव्य विभवो दण्डभृद्दण्डनायकः। दन्तप्रभिन्न भ्रमालो दैत्यवारणदारणः। दंष्ट्रलग्न द्वीपघटो देवर्थ नृगजाकृतः। धनधन्यपतिर्धन्यो धनदो धरणीधरः। ध्यानैक प्रकटो ध्येयो ध्यानं ध्यानपरायणः। नन्द्यो नन्दी प्रियो नादो नादमध्य प्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यनित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदम्। परात्परः पशुपतिः पशुपाशविमोचकः। पूर्णानन्दः परानन्दः पूरणपुरुषोत्तमः। पद्मप्रसन्ननयनः प्रणता ज्ञानमोचनः। प्रमाणप्रत्ययातीतः प्रणतार्भिनिवारणः। फलहस्तः फणिपतिः फेत्कारः फाणिताप्रियः। बाणशीताङ्घ्रियुगालो बालकेली कुतूहली। ब्रह्म ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः। ब्रह्मोत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। ब्रह्मन्नादाग्र्यचित्कारो ब्रह्मण्डाबलिमेखलः। वृक्षेव दत्तलक्ष्मीको भर्गो भद्रो भयापः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमभमनोरमः। मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः। महाबलो महावीर्यो महाप्राणो महामनः। यज्ञो यज्ञपतिर्यज्ञ गोप्ता यज्ञफलप्रदः। यशस्करो यगो गम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लानप्रियो लक्ष्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतः चक्षुर्विधाता विश्वतमुखः। वामदेवो विश्वनेता वज्री वज्रनिवारणः। विश्वबन्धन निष्कम्भाधारो विश्वेश्वर प्रभुः। शब्द ब्रह्म समप्राप्यः शम्भुशक्तिर्गणेश्वरः। शास्ता शिखाग्रनिलयः शरण्यः शिखरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः। संसार वैद्यः सर्वज्ञ सर्वभेषज भेषजम्। सृष्टिस्थितिलय क्रीडः सुरकुञ्जरभेदनः। सिन्दूरीता महाकुम्भः सदा सद्व्यक्तिदायकः। साक्षी समुद्रमथनः स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखी। हंसो हस्ति पिशाचीशो हवनं हव्यकव्यभुक्। हव्यो हूता प्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपः क्षमाभर्ता क्षमापरपरायणः। क्षिप्रक्षेमकरः क्षमानन्दः खौणिः सुरद्रुमः। धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीर श्रीपदो विजयप्रदः। सर्ववस्य करो गर्भदोषः पुत्रपौत्रदः। मेधादः कीर्तिदः शोकहारि दौर्भाग्यनाशनः। प्रतिवादी मुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निमेषस्तत्परः क्षणः। घटीमुहूर्तं प्रहारो दिवानक्तमहर्निशम्। पक्षमासो यनं वर्षो युगं कल्पो महालयः। राशिस्थारातिथिर्योग वारः कारणं शकं। लग्नं होरा कालचक्रं मेरु सप्तर्षयो ध्रुवः। राहुर्मन्द कविर्जीवो बुधो भैमो शशि रविः। कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत्। भूरपोऽग्निमरुद्व्योमाहं कृति प्रकृति पुमान्। ब्रह्म विष्णु शिवो रुद्र ईशः शक्तिः सदाशिवः। त्रिदशा पितरः सिद्धा यक्षरक्षंसि किन्नरः। सद्य विद्याधरा भूता मनुष्या पशवो खगः। समुद्रः सरितः शैला भूतं भव्य भवद्भवः। सङ्ख्यं पातञ्जलयोगः पुराणानि श्रुतिस्मृतिः। वेदङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं। वैखनसं भागवतं शाश्वतं पञ्चरात्रकं। शैवं पाशुपतं कालामुखं भैरवशासनं। शाक्तं वैनायकं सौरं जैनमार्हत संहिता। सदा सद्व्यक्तमव्यक्तं सचेतनमचेतनं। बन्धो मोक्ष्य सुखं भोगो योगो सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा स्रौ षड् वौ षड् वषड् नमः। ज्ञानं विज्ञानमानन्दो बुधः संविच्छमो यमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकनेकस्वरूपधृक्। द्विरूपो द्विभुजो द्विक्षो द्विरदो द्विपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः। त्रिधामात्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्विध वचो ब्रूति परिभ्रूति प्रवर्तकः। चतुर्थी पूजन प्रीतश्चतुर्थी तिथि सम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चस्य पञ्चकृत्यकृत्। पञ्चधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकारः पञ्चप्राणवभावितः। पञ्चब्रह्ममयस्फूर्ति पञ्चावरणवारितः। पञ्चभाष्य प्रियः पञ्चबाणः पञ्चशिवात्मकः। षट्कोणपीठ षट्चक्रधाम षड्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाद्रदः। षण्मुख षण्मुख भ्राता षट्शक्ति परिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मि भयभञ्जनः। षट्तर्कदूर षट्कर्म निरतः षड्रसाश्रयः। सप्तमातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तशक्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षि। श्रीगणमण्डितः सप्तछन्दो निधि सप्त होत सप्त स्वराश्रयः सप्तब्धिकेलिकासारः सप्तमातृ निसेवितः सप्तछन्दो मोदनादः सप्तछन्दो मखप्रभुः अष्टमूर्ति ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः अष्टशक्ति समृद्धश्रीरष्टैश्वर्यप्रदायक अष्टपीठ।